श्रूयते खलु मम ध्वनिः? श्रूयते। नमस्ते भगिनि। नमस्ते। कक्षायाः आरम्भं कुर्मः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। एतावत्पर्यन्तं यत् पठितं तदवगतं खलु? अवगतम्। आम् आचार्य। तर्हि एतावत्पर्यन्तम् अस्माभिः किं चिन्तितम् इति चेत् तत्र ग्रहणपक्षः यदि स्वीक्रियते चेत् ग्रहणपक्षः समाप्तः, तदनन्तरम् अग्रहणपक्षः आरब्धः। यदि अग्रहणपक्षः स्वीक्रियते तर्हि केचन दोषाः भवन्ति, यथा नुट् विधानं यत्र क्रियते तत्र ऋकारग्रहणं कर्तव्यं भवति। अन्यथा तत्र ऋकारे अवयवं रेफमादाय किमपि कार्यम् अस्माभिः कर्तुं न शक्यते इति कृत्वा तत्र किं स्यात्, नुड् विधिः नाम नुडागमः न स्यात्। अतः तद् विधानार्थं किं कर्तव्यम् इति चेत् तत्र सूत्रे तस्मात् नुट् द्विहलः ऋकारस्य च इति वक्तव्यं भवति इति एकः दोषः उक्तः आसीत्। यस्य तु मते गृह्यन्ते अवयवाः तद्मते तु दोषः नास्ति, यतः तत्र ग्रहणं भवति इति कृत्वा ऋकारे विद्यमानः रेफः गृह्यते, तर्हि हल्द्वयं सिद्ध्यति इत्यतः क्लेशः नास्ति इति विचारः कृतः आसीत्। अग्रे इतः परं वदन्ति यस्य मते ग्रहणं नास्ति, यस्य मते अवयवाः न गृह्यन्ते तस्य मते अपि क्लेशः नास्ति, अर्थात् दोषः नास्ति इति अग्रहणवादी वदति। कुतः इति चेत् तत्र यस्य मते ग्रहणं नास्ति तस्य मते किं सूत्रं क्रियते इति चेत् तस्मात् नुट् इति केवलं सूत्रं क्रियते। द्विहलः इति ग्रहणं नास्ति। किं सूत्रं क्रियते? तस्मात् नुट् इति केवलं सूत्रं क्रियते। तस्मात् नुट् द्विहलः इति ग्रहणं यदस्ति, द्विहलः इति यद्दलं तत् त्यज्यते। तर्हि अग्रहणपक्षे तस्मात् नुट् इति केवलं सूत्रमस्ति इति कृत्वा यस्मात् कस्मादपि नुडागमः सिद्ध्यति। केवलं हल् द्वयं यत्र अस्ति तत्र तावदेव नुट् इति नास्ति। सम्यक्? तर्हि यस्य मते अवयवाः न गृह्यन्ते तस्य मते अपि क्लेशः नास्ति। इदानीम् अवगतं वा? आचार्य, किन्तु यदा द्विहल् इति नास्ति तत्र सूत्रे, तर्हि यत्र कुत्रापि एक हल् अस्ति तत्र अपि एतत् कार्यं साधयितुं शक्यते, हल् नास्ति तत्र अपि एतत् कार्यं न भवति वा इति क्लेशः अस्ति, अग्रे अस्ति, विचारः अस्ति। यदि तस्मात् नुट् इति केवलम् उच्यते तर्हि अन्यत्र क्वचित् दोषः स्यात् खलु, अर्थात् यस्मात् नुट् न विवक्षितः तत्रापि नुट् प्राप्नोति खलु इति अस्ति, अग्रे क्लेशः अस्ति, तत् वारयन्ति, पश्यामः कथमिति। अस्तु वा? आक्षेपः अवगतः खलु? आक्षेपः नाम क्षम्यताम्, आक्षेपः न, समाधानम् अवगतं खलु? अर्थात् यस्य पक्षे ग्रहणं नास्ति, अवयवानां ग्रहणं नास्ति, तस्यापि मते किं कर्तुं शक्यते? नुडागमः साधयितुं शक्यते इति। नुडागमः तैः साधितः। कथम् इति चेत् तत्र द्विहल् इति दलं त्यक्त्वा। सम्यक् वा? यदि एवं क्रियते, यदि सूत्रे द्विहलः इति दलं न गृह्यते तर्हि भवतीभिः यथा इदानीम् उक्तं तदनुसारम् आटतुः इति एकं रूपमस्ति, तत्रापि नुडागमः प्राप्नोति। अट इति धातुः, अट इति धातोः लिट् लकारः, तत्र लिटः स्थाने तस् द्विवचनमिति कृत्वा तसः स्थाने परस्मैपदानां णलतुसु स्थलतु सणल्वमाः इत्यनेन सूत्रेण अतुस् लिट् लकारः इति कृत्वा लिट् धातोरनभ्यासस्य इत्यनेन द्वित्वं
अट अट अटुस् अतुस् इति स्थिते, क्षम्यताम्, अतुस् इति स्थिते हलादिशेषः इत्यनेन सूत्रेण यत्र द्वित्वं जातं तत्र अभ्याससंज्ञकस्य एकः हल् शिष्यते, अन्यः हलः लुप्यन्ते इति कृत्वा तत्र टकारस्य लोपे अकस्सवर्णे दीर्घः इत्यनेन सूत्रेण सवर्णदीर्घे आटतुः इति रूपं सिद्ध्यति। अस्तु, अत्र इदानीम् अस्माभिः किम् उक्तमस्ति, नाम अग्रहणवादिना किं सूत्रं कृतमस्ति इति चेत् तस्मात् नुट इति केवलमस्ति, सम्यक् वा? तस्मात् नुट् इति केवलम् उक्तमिति कृत्वा अट इति धातुः यद्यपि एकाल्, सम्यक् वा, तथापि किं स्यात्, अत्र नुडागमः स्यात्, तदा अनिष्टं किञ्चित् रूपं स्यात्, न तु आटतुः इति रूपम्। अयं दोषः, यदि सूत्रे द्विहल् ग्रहणं न आचार्य क्रियते। हा, आचार्य अट इति धातु एकाल कथम? किं किम्? अट इति धातु एकाल कथम अस्ति? टकारः एकः एव खलु, अल्। अल् अकार अपि अस्ति खलु आचार्य, अकार अल् नास्ति वा? एक अल् इति मया, क्षम्यतां, मया एकाल् इति उक्तं वा? एक हल् इति वक्तव्यमस्ति। आमाम्, एक हल् तर्हि आम् अट् इति। एकाल् न, क्षम्यतां, तत्र एकः एव हल् अस्ति इति, आमाम्, अस्तु वा? तत्र मम विवक्षा का आसीत् इत्युक्ते, यद्यपि एकाल् धातुः अस्ति तथापि अत्र नुडागमः स्यात्। आम्, यतः सूत्रे इदानीं द्विहल् ग्रहणं नास्ति, तर्हि यत्र हल् द्वयं तत्र केवलं नुडागमः इति नास्ति, यत्र अल् अस्ति तत्रापि नुडागमः स्यात्, अस्तु वा? अवगतः खलु दोषः? अतः इदानीम् अवगतम्। अतः इदं वारयितुम् अग्रे वदन्ति नास्ति, अत्र दोषः भवितुं नार्हति, अर्थात् तत्र आटतुः इत्यत्र नुडागमः न प्राप्नोति इति वदन्ति। कथम् इति चेत् तत्र सूत्रे तदग्रे तस्मात् नुट् द्विहलः इति सूत्रानन्तरम् अग्रे अश्नोतेश्च इति सूत्रं पठ्यते। तस्मात् नुट् द्विहलः इति सूत्रानन्तरम् अग्रे अश्नोतेश्च इति सूत्रं पठ्यते। किम् उच्यते तेन इति चेत् अशुधातोः किं प्राप्नोति, नुडागमः प्राप्नोति इति उच्यते। अशुव्याप्तौ इति यः धातुः अस्ति तस्यापि नुडागमः भवति इति अनेन सूत्रेण उच्यते, अस्तु वा? पश्यन्तु, इदानीं यदि द्विहलः इति ग्रहणं नास्ति सूत्रे, तस्मात् नुट् इति केवलं सूत्रमस्ति, तर्हि तेनैव सूत्रेण अशुधातोरपि नुडागमः सिद्धः। सत्यं वा? आम्, यदि एकः एव एकाल्, किम् इदानीं सूत्रे द्विहल् इति ग्रहणं नास्ति यदि, तर्हि इदानीं किं भवति स्म, अशुव्याप्तौ इत्यत्रापि किं सिद्ध्यति स्म, नुडागमः सिद्ध्यति स्म। सत्यं, यतः यस्मात् कस्मादपि अस्माभिः किं कर्तुं शक्यते, नुडागमः कर्तुं शक्यते इति उक्तं, तत्र द्विहल् धातोः तावदेव इति नास्ति इदानीं सूत्रे, तर्हि अशुव्याप्तौ इति धातोरपि नुडागमः तस्मात् नुट् इत्यनेनैव सूत्रेण सिद्धः। तर्हि पुनः किमर्थम् अश्नोतेश्च इति सूत्रमपेक्षितं, व्यर्थम्। सम्यक्? आम् आचार्य। अतः तद् सूत्रं व्यर्थं सत् किं ज्ञापयति इति चेत्, तत्र यदि अवर्ण उपधः धातुः भवति, यदि अवर्ण उपधः एकहल् धातुः, यदि अवर्णोपधः यदि एकहल् धातुः, तादृशस्य यदि नुडागमः कर्तव्यः, तर्हि केवलम् अशुव्याप्तौ इति धातोः तावदेव, न अन्येषाम् अवर्णोपध धातूनाम् इति नियमनं क्रियते। अवगतं वा? आम्, आचार्य। तर्हि इदानीम् अत्र तु
अट इति धातुः यः अस्ति सः एकहल् धातुः, परन्तु न अशुव्याप्तौ इति धातुः। आवरण उपधः धातुः अयं वर्तते अट इति, अतः अत्र किं न भवति, नुडागमः न भवति। वर्णोपधस्य केवलं कस्य इति चेत् अशुव्याप्तौ इति धातोः तावदेव नुडागमः। तद् भिन्नानाम् अवर्णोपधानां धातूनां नुडागमः नास्ति इति नियमनं कृतं वर्तते अश्नोतेश्च इत्यनेन सूत्रेण इति कृत्वा अत्र अट इति धातोः नुडागमः वार्यते। किन्तु आचार्ये अश्नोतेः इत्यत्र प्रतिपदोक्तत्वम् अस्ति खलु, तर्हि पुनश्च सूत्रस्य आधारः किमर्थम्? इत्युक्ते नावगतम्। अत्र अश् केवलं स्यात् धातोः, इति वा? हा, इत्युक्ते अश् धातोः कृते एव अस्ति, तर्हि तत्र साक्षात् सूत्रेण एव प्रतिपदोक्तत्वं कृतमस्ति खलु, उक्तमस्ति खलु यत् हा। अश् धातोः कृते, तर्हि पुनश्च एतादृश एक हल् इत्यस्य किमर्थं सहायता आवश्यकी इति मम प्रश्नः। पश्यन्तु, इदानीं केवलं यदि तस्मात् नुडिति तावदेव सूत्रं क्रियते चेत् अश्नोतेश्च इति सूत्रं नापेक्षितं खलु। आम्। शु इति धातोरपि साधयितुं शक्यते तेनैव, हम्म, तस्मात् नुडित्यनेनैव सूत्रेण। हम्म, तर्हि अशुधातुरपि सिद्धम्। आम्, तर्हि किमर्थं तत् सूत्रम् अपेक्षितम्? आम्, तथैव मम प्रश्नः अस्ति। सूत्रं तु अस्ति न, सूत्रं तु अस्ति एव खलु, तर्हि एवं सूत्रेण एव उक्तमस्ति, तर्हि पुनः एतादृश कल्पना सूत्रेण किमर्थं यत् किमुक्तमस्ति, सूत्रेण किमुक्तमस्ति इत्युक्ते केवलम् अशु इति धातोः नुडागमः भवति इति उक्तम्। सम्यक् वा? प्रश्नः अयं कुतः आम्। इति वा भवत्याः आशयः कः इति मम इतोपि न ज्ञातम्। अस्तु, अहम् एकवारं पुनश्च शृणोमि रेकार्डिङ्ग्, श्वः पृच्छामि आचार्य। श्वः पुनः अस्तु अस्तु। तर्हि इदानीम् अश्नोतेश्च इति यत् सूत्रं तद् ज्ञापकं भवति यत् एकहल् धातोः अवर्णोपधः यः धातुः एकहल् तादृशस्य यदि नुडागमः तर्हि केवलम् अशुधातोः तावदेव न अन्येषां धातूनाम् इति नियमनं कृतमिति कृत्वा अत्र अट इति धातोः यः नुडागमः प्राप्तः सः वारितः भवति इति वारणं क्रियते। सम्यक् वा? तर्हि यस्य मते अवयवाः न गृह्यन्ते तस्य मते क्लेशः तु नास्ति, दोषः तु वारितः। सम्यक् वा? तदेव अत्र लिख्यते भाष्ये, यस्यापि न गृह्यन्ते तस्याप्येषः न दोषः, द्विहल् ग्रहणं न करिष्यते, तस्मात् नुड् भवति इत्येव। सम्यक्, तस्मात् नुड् इति केवलं सूत्रं क्रियते, तत्र द्विहल् ग्रहणं न क्रियते, त्यज्यते, अतः अग्रहणपक्षे अपि क्लेशः नास्ति इति साधितम्। यदि न क्रियते, यदि द्विहल् इति ग्रहणं न स्यात् तर्हि आटतुः आटुः इत्यत्रापि प्राप्नोति, नुडागमः स्यात् तत्रापि। अश्नोति ग्रहणं नियमार्थं भविष्यति। अश्नोतेश्च इति सूत्रे यद् अश्नोति इति ग्रहणं क्रियमाणं तद् नियमार्थं क्रियमाणं वर्तते। कः नियमः तेन क्रियते इति चेत् अश्नोतेरेव अवर्णोपधस्य न अन्यस्य वर्णोपधस्य इति। तर्हि एवम् अनेन नियमनं क्रियमाणमस्ति इति कृत्वा किं ज्ञायते, तत्र यद्यपि सूत्रे द्विहल् इति दलं न स्वीक्रियते तथापि क्लेशस्तु नास्ति इति ज्ञातं भवति। अत्रापि सम्यक् वा? अत्रापि इदानीम् अश्नोति इत्यत्र अशुव्याप्तौ इति धातुः कस्मिन् गणे पठितः इति वक्तुं शक्यते वा? अश्नो अस्ति खलु, अशुव्याप्तौ अश्नोति खलु, आप्नोति, स्नाविकरणः अश्नोति, किं स्नाविकरणः कस्य गणस्य भवति? क्रियादिगणे वा? क्रियादिभ्यः एवं। क्रियादिभ्यः स्ना। तर्हि अनेन इदानीं प्रतिपकारः तत्र अग्रे स्पष्टं करोति, तत्र अश्नोति इति ग्रहणं यदस्माभिः तत्र नाम सूत्रे यत् कृतम्, अश्नोतेश्च इति तत्र सूत्रे यद् अश्नोति इति ग्रहणं कृतं तत् तेन किं ज्ञाप्यते इत्युक्ते स्नाविकरणः वर्तते। अश्नोति इति तत्र स्नाविकरणः वर्तते। तर्हि यत्र स्नाविकरणः वर्तते
तत्र नुडागमः न भवति इति नुडागम निवृत्त्यर्थम् अश्नोतेश्च इति सूत्रं चरितार्थम् इति वक्तुं शक्यते खलु। अश्नोति इत्यत्र श्नाविकरणप्रत्ययुक्तमिदं रूपं सत्यं। तर्हि यत्र इदानीं श्नाविकरणः वर्तते तत्र केवलं नुडागमः न भवति इति वदामः, अवर्णोपधस्य धातोः इति मास्तु कथनम्। अर्थात् अनेन सूत्रेण ज्ञापकं वक्तुं न शक्यते इति आशयः। कुतः इत्युक्ते इदं सूत्रं चरितार्थं वर्तते। कुत्र चारितार्थ्यमस्य इति चेत् यत्र यत्र श्नाविकरणः वर्तते तत्र तत्र चारितार्थ्यम्। सम्यक् वा? आम्। तर्हि तद् न व्यर्थम्, अतः व्यर्थं सत् अवर्णोपधस्य एकहल् धातोः नुडागमः यदि कर्तव्यः तर्हि अशुधातोरेव इति ज्ञापयितुमपि न शक्नोति इति चेत् अत्र उच्यते नास्ति, एवं वक्तुं न शक्यते, यतः अत्र बाध्यसामान्यचिन्तापक्षः स्वीक्रियमाणः वर्तते, बाध्यविशेषचिन्तापक्षः नास्ति। तेन केवलं श्नाविकरणः यत्र वर्तते तत्र तावदेव नुडागमः न वार्यते। यदि बाध्यविशेषचिन्तापक्षः आश्रितः स्यात् तर्हि केवलं यत्र श्नाविकरणः तत्र किं नुडागमः वार्यते इति वक्तुं शक्यते स्म। परन्तु अत्र बाध्य सामान्यचिन्तापक्षः वार्यमाणः इति कृत्वा अनेन सर्वेषामपि वारणं कृतं भवति, न केवलं श्नाविकरणस्य अपितु यत्र अवर्णोपधः एकहल् धातुः वर्तते तत्र सर्वत्रापि नुडागमः न भवति इत्यर्थः प्राप्यते अनेन। तर्हि कथम् अत्र अवर्णोपधस्य एकहल् धातोः इति ज्ञायते इति चेत् अशु इति धातुः अवर्णोपधः वर्तते इति कृत्वा तेन ज्ञायते। अशु धातुः अवर्णोपधः इति कृत्वा अन्येपि ये अवर्णोपधः धातवः सन्ति तादृश धातूनां नुडागमः वार्यते इति अनेन स्पष्टं भवति। तदेव तत्र प्रतिपकारः लिखति अश्नोतेरेव इति। सामान्येन अवर्णोपधः निवर्त्यते न तु अश्नातिरेव। सामान्यापेक्षत्वात् नियमज्ञापकस्य, नियमः यः क्रियमाणः वर्तते तत्र सामान्यपक्षः चिन्त्यमानः वर्तते न तु विशेष इति कृत्वा अनेन ज्ञायते इत्यर्थः। स्पष्टम्? स्पष्टम् इति चिन्तयामि एतावत्। अग्रे इदानीं तर्हि इदानीं किं साधितम् इत्युक्ते यस्य मते ग्रहणं नास्ति अवयवानां तस्य मतेऽपि क्लेशः नास्ति इति साधितम्। द्वितीयः दोषः उक्तः आसीत् लादेशे ऋकारग्रहणं कर्तव्यं भवति इति। तत्र लादेशस्य उदाहरणम् इतः परं दर्शयन्ति एकं। केऽपि पङ्क्तिं पठन्ति वा? किमस्ति? वार्तिकोक्त द्वितीय दूषण भाष्यं लादेशे च ऋकारग्रहणं कर्तव्यं, कृपोरोलः ऋकारस्य च इति वक्तव्यम्। इहपि यथा स्यात् किमस्ति? क्लुप्तः क्लुप्तवानिति यस्य पुनर्गृह्यन्ते क्लुप्तवानिति यस्य पुनर्गृह्यन्ते रः इति एव तस्य सिद्धम्। अत्र इदानीं वार्तिके तावदेव। वार्तिके अग्रहणं चेत् नुट किं नुट् विधि लादेश विधि विनामेषु ऋकारग्रहणं कर्तव्यं भवति इति उक्तमासीत्। तत्र नुड् विषये अस्माभिः एतावत्पर्यन्तं चिन्तनं कृतम्। इतः परम् अग्रे लादेशविषये वदन्ति। अग्रहणपक्षे लादेशे ऋकारग्रहणं कर्तव्यं भवति इति दोषः। तत्र कृपु सामर्थ्ये इति धातुः। सम्यक् वा? कृपु इति धातोः रेफस्य स्थाने लत्वं विधीयते कृपोरोलः इत्यनेन सूत्रेण। सम्यक् वा? पश्यन्तु इदानीं
किं नास्ति इत्युक्ते अवयवग्रहणं नास्ति। तर्हि ऋकारे विद्यमानः रेफः न गृह्यते। ऋकारे रेफस्य ग्रहणं न भवति इत्यतः कृपोरोलः इत्यनेन सूत्रेण तत्र किं न स्यात्, रेफस्य स्थाने लत्वं न स्यात्। सम्यक् वा? आम् आम् तत्र द्वयमिति मत्वा एतत् उक्तमस्ति वा आचार्य? इत्युक्ते तत्र पूर्वस्मात् एकः हल् इति तेन किं किं न अवगतम्। एकवारं कृपया पुनश्च अस्य स्पष्टीकरणं वदति वा? अनन्तरं पृच्छामि। यत्र लादेशाः सन्ति, लादेशः नाम लकारस्य स्थाने यत्र आदेशाः विधीयन्ते तत्र इत्यर्थः। कृपु इति धातोः यः ऋकारः वर्तते तदवयवः ऋकारावयवः यः रेफः तस्य स्थाने कृपोरोलः इत्यनेन सूत्रेण लत्वं क्रियते। सम्यक् वा? आम् तद् लत्वं रेफस्य स्थाने भवति, परन्तु इदानीं तु किमस्ति, वर्णग्रहणेन तदवयवानां ग्रहणं नास्ति इति अस्माभिः चिन्तनं क्रियमाणं वर्तते। तर्हि ऋकारग्रहणेन तदवयवः यः रेफः सः न गृह्यते। तर्हि किं भवति? लत्वं कर्तुं शक्यते वा? न शक्यते। नास्ति खलु? यतः किं नास्ति तत्र इदानीम् अस्माभिः ऋकारे विद्यमानः रेफः न गृह्यते। तर्हि अत्र रेफस्य स्थाने लत्वमपि न स्यात्। अतः किं वक्तव्यं? कृपोरोलः ऋकारस्य च इति वक्तव्यम्। अर्थात् यत्र ऋकारः वर्तते तत्रापि लत्वं भवति इति वक्तव्यम्। तदा तत्र कृपु इत्यत्र ऋकारः अस्ति इति कृत्वा लत्वं सिद्ध्यति, तेन च क्लिप्तः अथवा तु क्लिप्तवान् इति यद्रूपं तत् साधयितुं शक्यते। सत्यं वा? तर्हि सूत्रं बृहत् न भवति वा आचार्य? कर्तव्यं क्लेशः वारयितुं तु वक्तव्यमेव खलु। अतः एव सः दोषः, यस्य मते अवयवाः न गृह्यन्ते तस्य मते क्लेशः इति कृत्वा एवं ग्रहणं कर्तव्यं भवति इति दोषः। सम्यक् वा? यस्य तु नास्ति, यतः तत्र तु ऋकारे विद्यमानः रेफः गृह्यते इति कृत्वा रेफस्य स्थाने लत्वे कृते क्लिप्तः क्लिप्तवान् इति सिद्ध्यति रूपम्। श्रूयते खलु? आम् आचार्य। आम् श्रूयते। तर्हि अवगतं खलु एतावत्? हम्म लादेशे च ऋकारग्रहणं कर्तव्यं, कृपोरोलः ऋकारस्य चेति वक्तव्यम्। इहापि यथा स्यात् क्लुप्तः क्लिप्तवान् इति। यस्य पुनर्गृह्यन्ते रः इत्येव तस्य सिद्धम्। सम्यक् वा? एवम् एतावद् उक्त्वा अग्रे पुनः वदन्ति अग्रहणपक्षेऽपि अयं दोषः नास्ति इति दोषः वार्यते। तत्र कथं वार्यते इति श्वः पश्यामः। अद्य एतावत् भवतु। एतावत् स्पष्टम् इति भावयामि। यदि अत्र किमपि प्रष्टव्यमस्ति प्रष्टुं शक्यते, अन्यथा समापयामि। आम् आचार्य, मया दोषेण तत्र पूर्वम् उक्तवती तत् द्विहलग्रहणं तत्तु प्रथमदोषः अस्ति तत्तु वारितमस्ति। इदानीं द्वितीयदूषणमस्ति तत्र। सत्यं। अवगतम् इदानीम्। तर्हि अधुना अत्र समापयामः। अग्रिमं श्वः अनुवर्तयामि। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। धन्यवादाः। राम राम। धन्यवादः। धन्यवादः आचार्य। नमस्कारः आचार्य। शुभदिनम्।